अथर्ग्वेदे षष्ठाष्टके अष्टमोऽध्यायः ओ सोमः पुनानो अर्षति सहस्रधारो अद्यभिः वायोरिन्द्रस्य निष्कृतम् पवमानमवस्य मो विप्रमभिप्रगायत शुष्पाणम् देव पवन्ते वाजसातये सोमाः सहस्रवाचसः ीतये उत नो वाजसातये पवस्प बृहतीरिषाः किमजिन्दो सुवीर्यम् तेन सहस्रिणम् रयिम्बवन्तावासुवीर्यम् सुपानादेवास इन्दवः हरत्याः इयानानहेतृभिरसृक्रम् वाजसातये विवारमं यमाशवाः आश्रा अर्षन्तेन्दवोऽपि मत्सन्नवाः तथन् विरेव हस्त्योः तुष्ट इन्द्रायमत्सरः पवमानकनिक्रदत तिष्वाः मद्भिषो जे अपघन्तो अराणः पवमानाः स्वर्दृशाः यो नामृतस्य सीदता परिप्राशिष्य तत्कविः सिन्धोः रूर्मावधिश्रितः कारम् बिभ्रत् इराय देश बंद बफ़पन चोरा ता अपस्य बाहा परिश्रन बंद धन नसिम आदस्ते देवा अमत्सता यदि गोपर वसायते तेरी नानो विधा बदिज अत्रा संजिक्खते जुजा नत्ये फिरियो विवस्पत शुभ्रो नमः म्रदेयुवा ो न निर्णिजम् अधिश्रिते रश्चिगात्यण्याः वर्णमियर्जयम् विदे अभिक्षिपः समग्रदमर्जयन्ते पृष्ठा गृह्रदवादिनाः परियानिश्वार्थिवा पशो दिया स्मयोः एष धियात्यशोरोरथेभिराशुभिः च्छन्निन्द्रस्य निष्कृतम् एष जायते बृहते देवतासये यत्रामताः सहासते एष हितो विनीयतेऽन्तः शुभ्रामतापता यदि तुञ्जन्ति गोर्णयः एष शृङ्गाडितो सुभच्छिषे जे ज्योत्यो वृषाः नृम्णादथाः नहोजसा एष ुग्भिरीयते पाजी शुभ्रेभिरंशुभिः परिस्सिन्धो नाम्भवन् एष वशोः निबिद्धनापुरुषाय जीवाम् अति अपशादेशु गच्छति एतम् भ्रजन्ति मर्जमुभद्रोणेः स्वायवाः पदघ्राणम् महीषाः एतमुत्यन्तचक्षिपोः भृजन्ति सप्तपेदयाः स्वायुधम् मदिन्दमम् प्रते सोदार ओण्यो ओरसंवदाहाय कृष्पजे सर्गो नक्येतसःपादक्षस्य लक्ष्यमपोपसा नमन्धसा कोषामण्नप्तमप्सु दुष्टरं सोमम् पवित्र आसृज पुनेहीन्द्राहाय पादवे प्रपुरानस्य चेतसा सोमः पवित्रेः अर्षति क्रत्वा नमोऽमहीन्द्रसोमाः असृक्षदा महे परायकारिणाः पुनो रूपे अव्यये विश्वा अर्षन्मभिश्रियाः शूरो नमोषु तिष्ठति निषीकाराः सुरस्य वेदसाः कृषति श्चिदम् तना पुनान आयुषो अव्योवालम् विधा वसि वृत्राणि पूर्णयः सोमाः असुग्रमाशवाः अभिशुभानास इन्धवो वृष्टय पृथिवेमिव इन्द्रम् सोमाः सो अक्षरन्न पत्योर्मिर्मः सोमः पवित्रेः अर्षति ऋघ्नम् रक्षांसि देवयोः आकलशेषु धावति पवित्रे परिषिच्यते मुक्थैर्यज्ञेषु वर्धते अदित्रेषम् इष्टन् शूर्यन्न चोदयः अभिप्रा अनुषतमूर्धन्यस्य कारवाः तथा नाश्च प्रियम् मुर्त्वा वाजिनन्दरो ओर्विप्राः अभस्यवाः व्रजन्ति देवतार्था दे। रामीव्रः सरस्थमासदः चारुर्हृताय भीतयेः परिशुभानो गिरिष्ठाः पवित्रे सोमो अक्षाः मदे एषु सर्वदा असि त्वं मदे एषु सर्वदा असि अभवश्वैव अदोष असो देमा सम्मिति मदे एसु सरुवधा असि आयो विश्वा निवार्यावसो निहस्तयो मदे एसु संवधा असि यई मे रोदसि मही सम्मातरेह वदोहते मदे एसु सरुवधा असि परियो रोदसि उपे सत्यो वादे ए मदेशु सर्वदा असि स शुष्मिकलशेष्वा पुनानो अचिक्रदत् मदेशु सर्वदा असि यत्सो ओमचिप्रमुख्यम् दिव्यम् पार्थिवम्बसो तन्नः पुनान आभर युवम् इन्द्रश्च स्वर्पते इन्द्रश्च सो भगोपतिषाः पुनान आयुषस्तनयन्नदिबर्हिषे हरिः सन्यो निमासदत् न्त सोनोर्वत्सस्य मादराः कुपि दृषण्यन्तेभ्यः पुना नो गर्भमादरत् याश्रुन्दुभते पयाः उपशिक्षापतस्थुषोभियसमादेशत्रुषो पवमानविदारयिम् शत्रो सोपृष्ण्यन्निषुष्मन्निभय स्थिर दूरे वासतो अन्ति वा तव देवमेतयो बाले एविरन सते सक्तवानिष्बाह आवेशप्रताह सहिष्म आदरद्रभ्या वादन कोमन्तमिन्वते बलमानस् वा सहस्त्रणं परविश्व आविचेत सामृजस्य पवसेवते सरसो वश्रवो विदह अभ्यर्ष बृहत्यशो मगवत्यो ध्रुवं रयिं विशं स्तोत्रभ्या भर त्वं राजे वसुरथो गिरः सोमा विवेशिथ पुरा नो वह्ने अद्भुत स वह्निरप्सु दृष्टरो मृज्यमा नो गभस्योः सोमश्चमूषु सीदति क्रीणुर्मको नमम् अयुः पवित्रम् सोम गच्छसि तदत् सुवीर्यम् एते धाः सोमा इन्द्राय कृष्पयः मत्सरासस्पल्विदाः ृण्वन्तो अभियुजः सुश्व परियोः स्वयं स्तोत्रे वयस्कृताः वृथा क्रीडन्त हिन्दवः सधस्थमभ्ये गमिद सिन्धो रूर्वा व्यक्षरन् एते विश्वा अनिवार्या पवमाना समाशत हिता न सक्तयो रथे आस्मिन् मादिशे न्न वन्दधामादिशेः शुक्राःपवद्भवर्णसा एत हुद्ये अवीव शङ्काष्ठा अम्बाजिनोः अग्रत सतः प्रासाः विशुर्मम् एते सोमाः सहाशभोरथाः इव प्रवादिनाः सर्गाः सृष्टा अहेषत एतेवाता इवो रवः पर्जन्यस्येव वृष्टयाः अग्नेरिव भ्रमावृथाः एते पूताभि पश्चितः सोमाः सोदध्या आशिरः विवाव्यानशुद्धियाः एते मृष्टा अवत्याः स भ्रभांसो नमुः यक्षन्तः पथो रजाः एते पृष्ठा निरोदसोऽर्विप्रयन्तोऽव्या आनशुः उतेनमुत्तमम् रजाः न्तुमुत्तममनुप्रवत आशत उदेतमुत्तमा इम् त्वं सोम भणिभ्यावसुगव्याः निधारयः तदन् तन्तुमचिग्रदः सोमाः असृग्रमाशभोमतोर्मदस्य धारया अभिविश्वाः निकाव्याः अनुप्रत्नास आयमः पदन्नवीयो अक्रमुः प्रतेजनन्तसूर्यम् आपवमाननो फलार्यो अदाशुशोभयम् कथिप्रजापतीरिशाः अभिसोमाः स आयवन् मदम् अभिकोशम् मधुश्च्युतम् सोमो अर्षति तरुणसिर्दथा न इन्द्रियम् रसम् सुवीरो अभिषत्तिपाः इन्द्रायसोमवसे देवेभ्यः सधमाद्याः इन्दोभाजम् शिशाससे अस्य मदा मदाहानामिन्द्रोः वृत्राण्यप्रदे जघान जघानच्छनो प्रसोमासो अजन्विष पवमानास इन्दवः क्षीणाना अत्सुमृञ्जत अभिगावोऽ न प्रभता यदेः पुराणा इन्द्रमाशत प्रपवमानसन्मसि सोमेन्द्राय माधवेयतो विनीयसे नुमाद्याः इन्दो यदत्रिभिः श्रुतः पवित्रम् परिधावसि अरविन्द्रस्य धाम्नेः पवस्ववृत्रहन्तमोक्षेभिरनुमाद्याः सुजिह्पको अद्भुतः सुजिह्पकमुच्यते सोमः सुतस्य मध्वाः देवाभीरघशंसः पपस्पदक्षसादनो देवेभ्यः पीतजे एहरे मरुद्भ्यो वायवे मदाः पवमानधियाहितोभियो निङ्गनिक्रदत् धर्मणा वायुमाभिष सन्देवैश्यो पते वृषाः कविर्यो नावरिप्रियः वृत्रहादे एवमः विश्वाः रूपाण्याः विशन्पुरानो

म् भोरिधायसम् तमः्यन्भुरिदोर्जियासंवसानम् विवस्वतः पतिम् वाचो अदाभ्यम् तं सा नावयो हरिम् हिन्वन्त्यद्रिभिः अर्यतम् भोरिचक्षसम् दन्ताहिन्वन्ति वेधसः पवमानगिरावृधम् किं तविन्द्राय मत्सरम् एष कविरभिष्णुतः पवित्रे अधितोषते पुटा नो ख्यन्नपस्रिधाः एष इन्द्राय वायवे स्पर्जित्परिषिध्यते पवित्रे दक्षसाधनः एष नृगर्मिणीयते दिवो मूर्धा वृषाः सुतः सोऽवित् एष गव्युरचिक्रदत्तवमानो हिरण्ययोः इन्दुः सत्रादिदस्तुतः एष सूर्येण हासते पवमानो अधित्यपि पवित्रे वत्सरो मदाः एष्यशिष्यन्तरिक्षे विषाहरीः पुरा न इन्दुरिन्द्रमा एष पाजी हितोभिर्विश्वन्मनसस्पतीः अव्योवालम्बितावति एष पवित्रे पवित्रेः अक्षरत्सोमो देवेभ्यः सुतः विश्वादामान्याविषन् एष देवः शुभायते धियो नाममर्त्यः अत्रहा देहे पवीतमः एष लषाकरि कृष्यभिद्रोणानि धावति एष सूर्यमरोच यत्पमानो विचर्षणिः विश्वाधामानि विश्वविद एष सुष्म्यदाभ्यः सो मः पुरानो मर्षति देवावीरघशंसहा स्य धाराः अक्षरम् दृष्टः सुतस्योजसा देवा अनुप्रभोषतः सर्तिम् रजन्ति वेदसो घृणन्दः कारवो गिरा ज्योतिर्जज्ञानसो मतारिते पुनाय प्रभोवसो वर्ताः समुद्रमुख्यम् विश्वावसो निसञ्जयन्पवस्पसो मतारयाम्

आदशुष्मम् दृशाह्यम् वीरवन्तम् पुरःस्पृहम् अभस्पसोभारया अशोभो अधिकारया पवमानो अशिष्यदत अभिद्रोणाहन्यासतम् अप्सु मधुमत्तमम् हरिम् इन्वञ्च त्रिभिः इन्दमिन्द्राय पीतयेः सुनोता मधुमत्तमं सोममिन्द्राय वज्रिणेः चारु शर्ताय मत्सरम् स्वाध्या अः पवमानासो अक्रमो क्रयिम् गृह्ण्वन्ति चेतनम् इव स्पृथिव्या अधिभवेन्दोद्युम् न वर्धनः भवाभाजाः नाम् पतेः तुभ्यम् वाताः अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति दे महाः आप्याः यस्व ते विश्वदः सोमवृष्ण्यम् जस्य सङ्गते तुभ्यङ्गावो कृतम् प्रयोप्रो दु दुःख्रे अक्षितम् परिषिष्ठे अति सो भुवनस्य पदे भयम् इन्दो दक्षितो प्रसोमाः सोमदज्युतश्रवसे नो मको नाः सुधा विदधे अक्रमुः आलीन्द्रिलस्य जोषणो हरिम् हिन्मन्त्यत्रिभिः न्द्राय पीतलेः आदेम् हंसो यथा गणम् विश्वस्यापे वशन्वतिम् अद्योनगोऽपिरज्यते उभे सोऽ मा पचाकशम् नृगो न तत्त्वर्षसि शीलम् नृतस्य योनिमा अभिगावो अनूषतयोषा आचारमिव प्रियम् अगन्नानी यथाहितम् अस्मेतेः मखवद्भ्यश्च मह्यम् च वाःमाः सोऽतोपान्नयन्त्योर्मयाः वनानि महिषा इव अभिद्रोणानि शुभ्रा तस्य धारया वा जङ्गोमन्नक्षरन् सुता इन्द्राय माज वरुणाय मरुत्याः सोमाः अर्हन्ति विष्णवे तिस्रो वाचबुधीरते गावो भिमन्तिः हरिरेति हरिक्रदत अभिक्रह्मे मातराः मृज्यन्ते एव शिशुम् राजः समुद्रां चतुरोऽस्मभ्यम् सोमविश्वसहस्रिणाः प्रसुमानो धारयातनेन्दुर्हिन्वादो अर्षति सुत इन्द्राय वाजमे वरुणाय मरुत्याः सोमो िभिः दुहन्ति श्वनाभयाः भुवद्रिकस्य मर्जो भुवनिन्द्राय मत्सरः संरूपैरज्य देहलीः अभिवृतस्य विष्टवन् दुहदे वृष्टिमातरः चारुप्रियतमम् हविः समे नमः अर्षन्ति धेनोर्वाश्रो अवीवसत् आनः पवस्वधारया पवमानरयिम् रथुम् ययाज्यो दिर्विलासिनः इन्दो असमुद्रमीङ्खय पवस्व रायो धर्ता न ओजसा वया वीरेण वीरवो विश्यामपृतन्यतः क्षराणोऽभिवार्यम् प्रवाचमिन्दुरिष्यतिशिशासंवाजसा ऋषेः आयुधा संयर्भिर्वाचमीङ् खयम् पुराणम् वासयामसि सोमञ्जनस्य गोपतिम् विश्वो यस्य ऊरते जनो दाधारधर्मणःपतेः पुरानस्य प्रभो असोः असर्जिरथ्यो यथा पवित्रेः शम्भोः सुरः कार्ष्णन् वारीण्यक्रमेर समन्यसो मेरसि अभिरोषम् अनुश्चितम् स नोच्योतिं शिबोर्यमानभिरोचय कृत्रे दक्षाय नोहि नो शुम्भमा नृत्यमानो गभस्योः पवदेवारे स विश्वादासुषेवसु सोमो निपार्थिवा पवदावान्धरिक्ष्या आदिवृष्टमः दुर्गौ यज सो मरोहसि वीरजुश्च वहस्पतेः स सुदः पीतदे वृषाको मः पवित्रेः अर्षति विघ्नम् रक्षांसि देवयोः स पवित्रेक्षणो हरिरर्षति धर्षसि अभियोिङ्गनिक्रजत् समादीरोनादिवः पवमानोऽभिधाक्षोहावारमव्ययम् स त्रितस्यादिशा न विभवमानोऽचयत् सूर्यम् सह सवृद्रहाभ्याः सुतोपरि तदाभ्यः सोमो वाजमिवासरत स देवः कविनेसितो द्रोणानि धावति इन्दुरिन्द्राय मह्मनाः एष पुस्य विषारथोऽ व्यो वारेभिरर्षति गच्छन् वाजम् सहस्रिणम् एतन्त्रितस्य जोषणो हरिम् हिन्वन्यत्रिभिः न्द्राय पीतये एतन्त्यम् हरितो दशमनुम्रज्यन्ते एह पस्युवाह या कर्मदा शुम्भते एषस्य मानुषेष्वार्श्येनो न विक्षुसे ईदति गच्छन्द्रारो न जोषितम् एषस्य मत्योरसोपजष्टे दिवः शिशोः यमिन्दुर्वागमाविशत एषस्य पीतये सुतो हरिरर्षति तर्णसिः न्द्योनिमभिप्रियम् आसुरर्ष बृहन्नम्ना यत्र देवा इति ब्रवन् परिष्कृन्दन् अनिष्कृतम् जनाय यातयन्निशाः दृष्टिम् दिवः परिस्रव सुत एरिव नोजसा विलक्षाणो वि अयम् सयो दिवः परिहुयामापवित्रः इन्दो रोर्मा व्यक्षरत आविवासन् परावतो अथो अरुवावत सुतः इयसि च देवतो समीचीना अनूर हरिम् हिन्वन्त्य यो नामृतस्य सीतता पुराणो अक्रमेदभि विश्वामृतो विदर्शणिः शुम्भन्ति विप्रन् देतिभिः योनिवरुणोरुहद्गमलीन्द्रम् मृषाः सुतः ध्रुवे सदसि सेले नो नोहरयिम् महाविन्दोस्पभ्यम् सोम विश्वदाः आपवस्वसहस्रिणम् विश्वाः सोम पवमानत्युम् दवाभर मिदाः सहस्रिडीरिषाः स नः पुनानः आभरयिं स्तोत्रे सुबेर्यम् चरितुर्वगिराः पुनानयिम् िम् विषन्निन्दोलमुख्यम् प्रयेगाबोलोर्णयः स्पेषा अयासो अक्रमो चन्दः कृष्णामवद्वजुम् सुमितस्य मनामहे दिसेतुन्दुराव्यम् सात्वाम् सोदस्युमौरतम् शुण्डे वृष्टेरिवस्वनः पवमानस्य सुष्पिणाः चरन्ति विद्युतो दिवे आपवस्वमहे गोपदिन्दो हिरण्यवत् अश्वाद् सपवस्व विदर्शणः महीरोदसीभृण कुषाः सौर्यो नरश्मिः परिणः शर्मयन्त्याधारया सोमविश्वः सराहारसेव विष्टमम् जनयन्द्रोचनादिवो जनयन्नप्सु शूर्यम् वसाः लोगा अपो एष प्रत्नेन मन्मना देवो देवेभ्यः परि धारया पवते सुतः मार्थानाय दूर्वये भवन् देवाजसादये सोमाः सहस्रवाजसः प्रत्नमित्रयः पवित्रे परिषिध्यते क्रन्दन् देवाम् अजीलन अभिविश्वाः निवार्याभिदेवाः सोमः पुना हर्षति ओमन्नः सोम वीरवदश्वा वद्वायवत्सुतः मनस्पर्हेशाः योऽ इव मृद्यते योभिर्मदाय हरियतः तङ्गेर्भिर्वाशयामसे तन्नो विश्वा अवस्यु ो गिरः शुम्भन्ति पूर्वथा इन्दु पीतये पुनो या आदि सोमो अगिर्भिः परिष्कृतः विप्रस्य मेऽध्याः तिथेः पवमानविदारयिमस्मभ्यम् सोमशुश्रियम् इन्दोः सहस्रवर्चसम् इन्दुरत्यो न वाचसृत्वनिक्रन्ति पवित्रः यदक्षारति देवयोः पवस्ववाचसातरे विप्रस्य गृणतो कृते सोपरास्व इति षष्ठाष्टकेष्टबोध्यायः